सर्वेभ्यो नमो नमः। भवतां समेषां ईपीजी पाठशाला परियोजनायाम् अहं सुस्वागतं व्याहरामि। अहं वैद्यसुब्रह्मण्याभिधेयः राष्ट्रीयसंस्कृतसंस्थानस्य वेदव्यासपरिसरे व्याकरणविभागे अध्यापकः अस्मि। अधुना पाठे अस्मिन् विसर्गसन्धिप्रकरणात् इदुदुपधस्य च प्रत्ययस्य तथा शर्परे विसर्जनीयः इति सूत्रमधिकृत्य अस्मिन् पाठे प्रतिपादयामि। आदौ इदुदुपधस्य च प्रत्ययस्य इति सूत्रस्य व्याख्यां पश्यामः। इदुदुपधस्य च प्रत्ययस्य इति हि सूत्रम्। इदुदुपधस्य च अप्रत्ययस्य इति त्रीणि पदानि सन्ति अस्मिन् सूत्रे। एणश्शः इत्यस्मात् सूत्रात् शः इति प्रथमान्तं पदम् अनुवर्तते। कुप्पौ कफ्पौ च इत्यस्मात् सूत्रात् कुप्पोः इति सप्तम्यन्तं पदं च अनुवर्तते। विसर्जनीयस्य सः इत्यस्मात् सूत्रात् विसर्जनीयस्य इति षष्ट्यन्तं पदम् अनुवर्तते। इत् च उत् च इदुतौ। इदुतौ उपधे यस्य सः इदुदुपधः। उपधा नाम अलोन्त्यात् पूर्व उपधा इति सूत्रेण उपधा संज्ञा विधीयते। अन्तिमादलः पूर्वः वर्णः उपधा संज्ञको भवति। एवं च इकारः उकारश्च उपधायां यस्य शब्दस्य सः शब्दः इदुदुपधः भवति। तस्य इदुदुपधस्य इदुदुपदसमुदायस्य अवयवः यः विसर्गः तस्य विसर्गस्य इदुदुपदस्य इति शब्दस्य विसर्जनीयस्य इत्यत्र वैयदिकरण्येन अन्वयः। तथा च इदुदुपदस्य समुदायस्य अवयवः यः विसर्गः तस्य विसर्गस्य इत्यर्थः लब्धः। अप्रत्ययस्य इत्येतत् विसर्जनीयस्य इत्यत्र सामानाधिकरण्येन अन्वेति। अप्रत्ययः यः विसर्गः इति अर्थात् प्रत्ययभिन्नः यः विसर्गः तस्य विसर्गस्य इति दीक्षितः अयमर्थः अभिप्रैति। अप्रत्ययस्य विसर्जनीयस्य इत्यनयोः सामानाधिकरण्येन अन्वयः इति दीक्षितः अभिप्रैति। तेन प्रत्ययभिन्नः यः विसर्गः तस्य विसर्गस्य इत्यर्थः दीक्षितमते। शब्दरत्नकृत्तु अप्रत्ययस्य इत्येतद् विसर्गस्य इत्यत्र वैयधिकरण्येन अन्वेति इत्यभिप्रैति। दीक्षितमते अप्रत्ययस्य विसर्गस्य इत्यनयोः सामानाधिकरण्येन अन्वये सूत्रार्थकः स्यात् इति चेत् इदुदुपदशब्दावयवः यः प्रत्ययभिन्नः विसर्गः तस्य विसर्गस्य शकारः स्यात् कुप्वोः परयोः इत्यर्थः सिद्ध्यति। आदौ दीक्षितमतं निरूप्य अनन्तरं शब्दरत्नकृदाशयः प्रतिपाद्यते। अत्र इदुतौ उपधे यस्य इदुदुपधः इति कश्चन समुदायः अत्र उपधा शब्देन आक्षिप्यते। आक्षेपात् कश्चन समुदायः लब्धः। अलोन्त्यात् पूर्व उपधा इति सूत्रेण अन्त्यात् पूर्ववर्णस्य उपधा संज्ञायाः विधानात् अन्त्यशब्देन अवयववाचकेन समुदायः कश्चन अत्र आक्षिप्यते। अतः उपधात्वम् इति समुदायनिरूपित अवयवत्वमेव। तथा च दीक्षितमते इदुदुपधशब्दावयवः यः प्रत्ययभिन्नः विसर्गः तस्य विसर्गस्य शकारः स्यात् कुप्पोः परयोः इत्यर्थः लब्धः। अस्य उदाहरणम् अग्रे पश्यामः। निहि प्रत्यूहम् इत्यत्र इदुपधः शब्दः निहि तदवयवः विसर्गः प्रत्ययभिन्नः। अतः तस्य विसर्गस्य पकारे परे शत्वे निष्प्रत्यूहम् इति रूपम्। अत्र निहि इति निस् अथवा निर् इत्यनयोः प्राद्योः तत्र ऋत्वे विसर्गे कृते निहि इति रूपम्। निहि प्रत्यूहम् इत्यवस्थायां विसर्गस्य प्रत्ययभिन्नत्वात् निश्शब्दावयवत्वात् प्रत्ययभिन्नत्वात् तत्र विसर्गस्य शकारे निष्प्रत्यूहम् इति रूपम्। एवमेव दुष्कृतम् इति उदुपधस्य शब्दस्य अवयवस्य विसर्गस्य षत्वे उदाहरणं दुष्कृतम् इति। एवं च रूपद्वयम् अत्र सिद्ध्यति निष्प्रत्यूहं दुष्कृतम् इति। एवम् अन्यानि उदाहरणानि च बोध्यानि। अप्रत्ययस्य इत्यस्य विसर्जनीयस्य इत्यत्र सामानाधिकरण्येन अन्वयः इति दीक्षितमतस्य निरूपणम् इदानीं क्रियते। अप्रत्ययस्य इति शब्दस्य
विसर्जनीयस्य इत्यत्र सामानाधिकरण्येन अन्वेति इति दीक्षितः अभिप्रैति। तेन प्रत्ययभिन्नो यो विसर्गः तस्य इत्यर्थः लब्धः। तेन प्रत्ययभूतस्य विसर्गस्य षत्वं नास्ति इत्यर्थः फलितः। एवं सति अत्र आशंका उदेति प्रत्ययरूपविसर्गस्तु अप्रसिद्धः। एवं सति प्रत्ययभूतस्य विसर्गस्य षत्ववारणं च अनावश्यकमेव इति। तस्य समाधानम् उच्यते अग्निः करोति। अग्निः इत्यत्र विसर्गस्य प्रत्ययत्वं प्रसिद्धम्। तत्र सुप्रत्ययस्य यः सकारः स एव तत्र विसर्गाकारेण परिणतः। सकारः रुत्वं प्राप्य तच्च रुत्वं खरवसाणयोर्विसर्जनीयः इति सूत्रेण विसर्गाकारेण परिणतः वर्तते। अतः अत्र प्रत्ययरूपविसर्गः अस्ति। अतः तस्य षत्ववारणाय अप्रत्ययस्य इति पर्युदासः सार्थक एव इति। तस्मिन् विसर्गे स्थानिवदादेशोणल् विधौ इति सूत्रेण स्थानिवद्भावेन प्रत्ययत्वं सम्पाद्यते इति। एवञ्च विसर्गे सुप्रत्ययगत प्रत्ययत्वं स्थानिवद्भावेन विसर्गे अतिदिश्य प्रत्ययरूपः विसर्गः प्रसिद्धः वर्तते। अतः तस्य षत्ववारणाय अप्रत्ययस्य इति पर्युदासः सार्थकः इति प्रतिपादितम्। एवं उक्ते सति पुनः अत्र आशंका उदेति अग्निः इत्यत्र विसर्गे स्थानिवद्भावेन प्रत्ययत्वम् अतिदेष्टुं दुर्लभम्, अतिदेष्टुं न शक्यते। यतः अतिदेशं प्रति त्रिपादी असिद्धा। स्थानिवदादेशोणल् विधौ इति सूत्रं सपादसप्ताध्यायीस्थम्। स्थानिवत् सूत्रदृष्ट्या अत्र विसर्गस्य आदेशस्य अदर्शनात् अतिदेशस्य प्रसक्तिरेव न। अतः विसर्गे स्थानिवद्भावेन प्रत्ययत्वं दुर्लभम् इति। तस्य समाधानम् उच्यते अप्रत्ययस्य इति निषेध एव व्यर्थः सन् अतिदेशदृष्ट्या त्रिपाद्याः सिद्धत्वं ज्ञापयति। अप्रत्ययस्य निषेधः व्यर्थः स्यात् एवं सति यदि स्थानिवत् सूत्रदृष्ट्या तत्र त्रिपाद्याः विसर्गादेशविधायकस्य शास्त्रस्य असिद्धत्वे अप्रत्ययस्य इति निषेधः एव व्यर्थो भविष्यति। अतः अप्रत्ययस्य इति निषेधेनैव अतिदेशदृष्ट्या त्रिपाद्याः सिद्धत्वं ज्ञाप्यते। अतएव अग्निः इत्यादौ रोः विसर्गश्च सिद्ध्यति। ऋत्वविधायकशास्त्रस्यापि ससजुषोरुः इति शास्त्रस्यापि त्रैपादिकत्वेन तस्यापि अतिदेशदृष्ट्या असिद्धत्वे अग्निर् इत्यत्र रेफे प्रत्ययत्वातिदेशाभावे तस्य सुबन्तत्वाभावात् अग्निरिति शब्दस्य सुबन्तत्वाभावात् सुबन्तप्रयुक्तपदत्वाभावात् खरि अवसाने च परे रेपस्य विसर्गः स्यात् पदान्ते इत्यर्थकेन खरवसानयोर्विसर्जनीयः इति सूत्रेण पदान्ते वर्तमानस्य रेपस्य विधीयमानः विसर्गः अग्निरित्यत्र न स्यात्। रेफस्य प्रत्ययत्वादिदेशं विना पदान्तत्वदुर्लभम्। एवं सति प्रत्ययत्वं विसर्गे स्थानिवद्भावेन सुगममेव। एवं पदान्तरेपस्य विसर्गविधानमेव अतिदेशं प्रति त्रिपाद्याः सिद्धत्वं ज्ञापयति इत्युच्यताम्। यतः अतिदेशं विना रेफान्तस्य पदस्य रेपस्य विसर्ग एव न स्यात्। अतः अप्रत्ययस्य इति निषेधः व्यर्थः सन् अतिदेशशास्त्रदृष्ट्या त्रिपाद्य सिद्धत्वकल्पनं मास्तु इति आशंका पुनः अत्र कृता। तस्य समाधानम् उच्यते पुनः इत्यादौ विसर्गविधानस्य पुनः पुनर् इति शब्दस्य पुनः इति शब्दस्य विसर्गविधानस्य अतिदेशं विना एव चारितार्थ्यं वर्तते। तत्र च पुनर्सु इत्यत्र सुलोपोत्तरम् अव्यादाप्सुपः इति सूत्रेण सुलोपो भवति। तत्र सुलोपोत्तरं तत्र पुनर् इत्यत्र प्रत्ययत्वादिदेशं विना पुनर् इत्यस्य प्रत्ययलक्षणेन पदत्वात् रेपस्य पदार्थवृत्तित्वात् रेपस्य विसर्ग सिद्ध्या विसर्गदृष्ट्या विसर्गविधानस्य अतिदेशं प्रति त्रिपाद्या सिद्धत्वे ज्ञापकत्वकल्पनं न युक्तम्। अतः एतत् सूत्रस्थम् अप्रत्ययस्य इति ग्रहणमेव तज्ज्ञापकम् इति वक्तव्यम्। पुनर्स् इत्यत्र जातपदसंज्ञायाः एव सुलोपोत्तरं केवले रेपान्ते अतिदेशात् रेफस्य पदान्तवृत्तित्वात् अत्रापि अतिदेशस्य सत्वात् विसर्गविधानमेव अतिदेशं प्रति त्रिपाद्याः सिद्धत्वे ज्ञापकं भवतु इति पुनराक्षेपे कृते अत्र रेपे प्रत्ययत्वस्य अतिदेशो न। अग्निरित्यादौ रेपे सुप्रत्ययत्वस्य अतिदेशाभावे
तस्य पदत्वाभावात् रेपस्य विसर्गो न स्यात् तस्य पदान्तत्वाभावात्। पुनरित्यत्र तु पदत्वस्य अतिदेशो भवति इति वैलक्षण्यम्। अतः अत्र अप्रत्ययस्य इत्ययम् अंश एव अतिदेशं प्रति त्रिपाद्या सिद्धत्वे ज्ञापकम् इति वक्तव्यम्। एवञ्च अप्रत्ययस्य इत्यनेन त्रिपाद्याः अतिदेशं प्रति सिद्धत्वज्ञापनेन अग्निः इत्यादौ विसर्गे प्रत्ययत्वस्य अतिदेशः भवत्येव। तेन प्रत्ययरूपः विसर्गः प्रसिद्ध्यति। तत्र षत्ववारणाय अप्रत्ययस्य इति पर्युदासः सार्थकः। अचः परस्मिन् पूर्वविधौ इति अतिदेशशास्त्रदृष्ट्या तु त्रिपादी असिद्धा एव। स्थानिवदादेशो नल् विधौ इति अतिदेशशास्त्रदृष्ट्या तु त्रिपादी सिद्धा इति अनेन अप्रत्ययग्रहणेन ज्ञाप्यते। पूर्वत्रा सिद्धेन स्थानिवत् इति वचनं च अचः परस्मिन् पूर्वविधौ इति सूत्रस्य त्रिपाद्याम् अप्रवृत्तेः प्रपञ्चभूतमेव। एवञ्च अप्रत्ययस्य विसर्जनीयस्य इत्यस्य प्रत्ययभिन्नस्य विसर्जनीयस्य षत्वं प्रत्ययभूतस्य विसर्जनीयस्य षत्वं न इत्यर्थः फलितः। तेन अग्निः करोति इत्यादौ विसर्गस्य प्रत्ययत्वात् षत्वं वार्यते इति दीक्षितः अभिप्रैति। एवं यदि अप्रत्ययस्य विसर्जनीयस्य इत्यस्य प्रत्ययभिन्नस्य विसर्जनीयस्य षत्वमिति व्याख्यास्यते तर्हि मातुः कृतम् इत्यत्र विसर्गस्य षत्वं स्यात्, परन्तु तत्र षत्वं नेष्टं। तत्र विसर्गस्य प्रत्ययावयवत्वात् प्रत्ययत्वाभावात् प्रत्ययभिन्नत्वात् षत्वं दुर्वारं स्यात् इति आक्षेपे जाते तस्य समाधानमुच्यते। कस्कादिगणे षत्वसिद्धये भ्रातुष्पुत्रः इति शब्दस्य पाठेन ङसिङसोः अतस्थाने उकारात् परस्य विसर्गस्य षत्वं नेति ज्ञाप्यते। अर्थात् एकादेशशास्त्रनिमित्तकस्य विसर्गस्य षत्वं न इति ज्ञाप्यते कस्कादिगणे षत्वसिद्ध्यर्थं पठितेन भ्रातुष्पुत्रः इति शब्देन। भ्रातुः पुत्रः इत्यत्रापि विसर्गस्य प्रत्ययभिन्नत्वेन तस्य विसर्गस्य प्रत्ययावयवत्वात् प्रत्ययभिन्नत्वेन इदुदुपदस्य च प्रत्ययस्य इति सूत्रेणैव षत्वे सिद्धे षत्वसिद्ध्यर्थं कस्कादिगणे भ्रातुष्पुत्र शब्दस्य विसर्गस्य प्रत्ययभिन्नत्वेपि षत्वं न भवति। भ्रातुः पुत्रः इत्यत्रापि विसर्गस्य प्रत्ययभिन्नत्वेन इदुदुपदस्य च प्रत्ययस्य इति सूत्रेणैव षत्वे सिद्धे पुनः तत्र षत्वसिद्ध्यर्थं कस्कादिगणे भ्रातुष्पुत्र शब्दः पाठः व्यर्थः सन् भ्रातुः पुत्रः इत्यत्र विसर्गस्य प्रत्ययभिन्नत्वेपि तत्र षत्वसम्पादनार्थम्। अतः तद्व्यर्थं सत् किं ज्ञापयति एकादेशशास्त्रनिमित्तकस्य विसर्गस्य षत्वं न भवति इदुदुपदस्य च प्रत्ययस्य इति सूत्रेण इति ज्ञापयति। अतः मातुः कृतम् इत्यादौ विसर्गस्य तत्र षत्वं न भवति। तत्र विसर्गस्य एकादेशशास्त्रनिमित्तकत्वं कथमिति निरूप्यते। इदानीं मातृशब्दात् ङसि प्रत्यये कृते अनुबन्धलोपे मातृ अस् इति जाते ऋतवुत् इति सूत्रेण ऋकारस्य अकारस्य च स्थाने पूर्वपरयो स्थाने उकारादेशे रपरत्वे मातुर्स् इति जाते तत्र सस्य रात्सस्य इति सूत्रेण लोपे रेपस्य विसर्गे च कृते मातुः इति रूपम्। यद्यपि अत्र विसर्गस्य एकादेशशास्त्रं साक्षात् निमित्तं न अपितु उर् इत्यादेशस्यैव एकादेशशास्त्रं निमित्तं तथापि परंपरया एकादेशशास्त्रं विसर्गस्य प्रयोजकमेव। एवञ्च मातुः इत्यत्र विसर्गस्य परंपरया एकादेशशास्त्रनिमित्तकत्वं वर्तते। अतः तत्र विसर्गस्य एकादेशशास्त्रनिमित्तकत्वात् षत्वे प्राप्ते कस्कादिगणे भ्रातुष्पुत्रः इति शब्दपाठेन षत्वं वार्यते इति समाहितं दीक्षितेन। परन्तु अत्र शब्दरत्नकृत अप्रत्ययस्य इत्यस्य विसर्जनीयस्य इत्यत्र वैयधिकरण्येन अन्वयः न तु सामानाधिकरण्येन अन्वयः इति अभिप्रैति। वैयधिकरण्येन अन्वये तु प्रत्ययावयवभिन्नः यः विसर्गः तस्य विसर्गस्य षत्वम् इत्यर्थः सिद्ध्यति। प्रत्ययावयवस्य विसर्गस्य तु न षत्वम् इत्यर्थः फलितः। दीक्षितोक्तवत् सामानाधिकरण्येन अन्वये तु अग्निः करोति इत्यत्र षत्वे वारितेपि कविभिः कृतम् इत्यत्र अनिष्टं षत्वं दुर्वारं स्यात्। तत्र भिसः सकारस्य स्थाने प्रवृत्तस्य विसर्गस्य प्रत्ययावयवत्वेन
प्रत्यय भिन्नत्वात् सामानाधिकरण्येन अन्वय पक्षे षत्वं स्यादेव तेन अनिष्टं स्यात् अतः कविभिः कृतम् इत्यत्र षत्ववारणाय वैयधिकरण्यान्वयः वक्तव्यः तेन प्रत्ययावयवस्य विसर्गस्य षत्वं न इत्यर्थलाभात् तत्र विसर्गस्य प्रत्ययावयवत्वात् षत्वं न भवति इति इष्टं च सिद्ध्यति। इत ऊर्ध्वम् अप्रत्ययस्य इत्यस्य विसर्जनीयस्य इत्यत्र वैयधिकरण्यान्वयः अप्रत्ययस्य इत्यस्य विसर्जनीयस्य इत्यनयोः सामानाधिकरण्येन अन्वये सुप्रत्ययस्य स्थाने आगतस्य विसर्गस्य स्थानिवद्भावेन प्रत्ययत्वात् तस्यैव षत्ववारणम् अभिप्रेतं स्यात्। एवं सति असोः विसर्जनीयस्य इत्येव ब्रूयात्। अप्रत्ययग्रहणं तर्हि व्यर्थमेव स्यात् अस्मिन् सूत्रे। किंच सामानाधिकरण्येन अन्वये नित्यं समासे अनुत्तरपदस्थस्य इति सूत्रे अनुत्तरपदस्थस्य इति शब्दस्य वैयर्थ्यं च स्यात्। परमसर्पिः कुण्डिका इत्यत्र षत्ववारणार्थं हि अनुत्तरपदस्थस्य इति शब्दः प्रयुक्तः। यदि प्रत्ययभिन्नस्य विसर्गस्य षत्वम् इति सामानाधिकरण्येन अन्वये सर्पिः इत्यत्र विसर्गस्य प्रत्ययभिन्नत्वात् अनेन सूत्रेण षत्वं दुर्वारं स्यात्। एवं सति अनुत्तरपदस्थस्य इत्यस्य ग्रहणं च व्यर्थं स्यात्। किंच नित्यं समासे अनुत्तरपदस्थस्य इति सूत्रभाष्यासंगतिश्च भवति सामानाधिकरण्येन अन्वये। तत्र हि भाष्ये अथ अव्युत्पन्नं प्रातिपदिकं सर्पिरादि ततो नित्ये प्राप्ते इसुसो सामर्थ्ये इति विभाषा आरभ्यते इत्युक्तम्। एतद् असंगतं स्यात् इदं भाष्यवचनं। सृपेरिस् इत्यौणादिक सूत्रेण सृप् धातो इस् प्रत्यये कृते सर्पिः इति रूपं व्युत्पत्तिपक्षे बोध्यम्। अव्युत्पन्नं सर्पिस् इति प्रातिपदिकं च वर्तते इति अपरः पक्षः। सर्पिस् शब्द विषये व्युत्पत्तिपक्ष अव्युत्पत्तिपक्षश्च उभयं वर्तते। यदा सर्पिः इति अव्युत्पन्नं प्रातिपदिकम् इति स्वीक्रियते तदा इदुपदस्य च प्रत्ययस्य इत्यनेन नित्यतया षत्वे प्राप्ते विकल्पेन षत्वसिद्धये इसुसो सामर्थ्ये इति सूत्रमारब्धम् इति पूर्वोक्त भाष्यवचनस्य अर्थः भवति। एतदर्थपरकं तद्भाष्यम् असंगतं स्यात् यदि अप्रत्ययस्य विसर्जनीयस्य इत्यनयोः सामानाधिकरण्येन अन्वये स्वीकृते तु। कथमिति चेत् प्रत्ययभिन्नस्य षत्वविधानात् इदुपदस्य च प्रत्ययस्य इति सूत्रेण व्युत्पत्तिपक्षे अव्युत्पत्तिपक्षे वा भवतु सर्पिः इत्यस्य अव्युत्पन्न प्रातिपदिके नित्यं षत्वं प्राप्नोति इति यद् कथितं तदसंगतं स्यात्। अर्थात् तथा अव्युत्पन्नं प्रातिपदिकं सर्पिरादि इति कथनम् असंगतं स्यात्। यतः अव्युत्पत्तिपक्षे सुतरां तत्र प्रत्ययस्य प्रत्ययभिन्नत्वात् षत्वं प्राप्नोत्येव। व्युत्पत्तिपक्षे च तत्र विसर्गस्य प्रत्ययावयवत्वात् प्रत्ययभिन्नत्वात् तत्र व्युत्पत्तिपक्षेपि इदुपदस्य च प्रत्ययस्य नित्यं षत्वं प्राप्नोति। एवं सति सर्पिः इति यदा अव्युत्पन्नं प्रातिपदिकं तदानीं नित्यतया प्राप्नोति। एवं नित्ये षत्वे प्राप्ते तद्वारणार्थम् इसुसो सामर्थ्ये इति सूत्रमारब्धं विकल्पेन इति यत् कथनमस्ति अव्युत्पन्नं प्रातिपदिकम् इत्यस्मिन् पक्षे नित्यतया षत्वं प्राप्नोति इति तत्र अव्युत्पन्नं प्रातिपदिकम् इति वाक्यमेत् प्रयुक्तं तत् सर्वात्मना असंगतं भवति। अतः पूर्वोक्तैः प्रमाणैः एतद् अवगन्तुं शक्यते अत्र प्रत्ययस्य विसर्जनीयस्य इत्यनयोः सामानाधिकरण्येन अन्वयः न स्यादिति। वैयधिकरण्यान्वयेन तु तदसाङ्गस्त्यम्। तदा प्रत्ययावयवभिन्नस्य विसर्गस्य षत्वविधानात् अनेन सूत्रेण सर्पिः इत्यत्र व्युत्पत्तिपक्षे विसर्गस्य प्रत्ययावयवत्वात् प्रत्ययावयवभिन्नत्वाभावात् षत्वस्य प्राप्तिरेव न व्युत्पत्तिपक्षे। अव्युत्पत्तिपक्षाङ्गीकारे तत्र विसर्गस्य प्रत्ययावयवभिन्नत्वात् षत्वं नित्यं प्रवर्तते। एवं सति तत्र भाष्ये अव्युत्पन्नं प्रातिपदिकम् इति कथनम् उचितं भवति। तस्मात् पूर्वोक्ताभिः युक्तिभिः एतद् निर्णीयते इदुपदस्य च प्रत्ययस्य इत्यस्मिन् सूत्रे प्रत्ययपदं प्रत्ययावयवपरम्। अतः प्रत्ययावयवभिन्नस्य विसर्गस्य षत्वम् इति अप्रत्ययस्य विसर्जनीयस्य इत्यस्मात् शब्दात् अर्थः लब्धः स एव अर्थः उचितश्च। अतएव कविभिः कृतम् इत्यादौ विसर्गस्य प्रत्ययावयवत्वात् षत्वं न भवति। अग्निः करोति इत्यादौ तु
विसर्गस्य व्यपदेशिवद्भावेन प्रत्ययावयवत्वं स्वीकृत्य षत्वं वारणीयमित्यभिप्रायः। एवं सिद्धान्तभूते अस्मिन् अर्थे च मातुः कृतमित्यत्र षत्वं प्राप्नोत्येव। तत्र मातृशब्दात् ङसि प्रत्यये कृते अनुबन्धलोपे मातृ अस्थिति स्थितिः। अत्र प्रत्ययत्वधर्मः अस् इत्यत्र वर्तते, न केवलम् अकारे न केवलं सकारे। स च प्रत्ययत्वधर्मः अस् समुदायवृत्तिधर्मः। तदुत्तरं ऋकाराकारयोः एकादेशे उर् इत्यस्मिन् इत्येकादेशे कृते उर् इत्यस्मिन् आदेशे प्रत्ययत्वम् अतिदेष्टुं न शक्यते, यतः ऋकारकारयोः स्थाने उर् आदेशः आगतः। तत्र प्रत्ययत्वस्य अकारमात्र अवृत्तित्वात् अथवा ऋकारमात्र अवृत्तित्वात् ऋकारे प्रत्ययत्वधर्मः नास्ति। मातृशब्दावयवे ऋकारे प्रत्ययत्वधर्मः नास्ति। प्रत्ययावयव यः अकारः तन्मात्रं तत्रैव प्रत्ययत्वधर्मोऽपि नास्ति। एकादेशोत्तरं यः सकारः प्रत्ययावयवः अवशिष्टः, तस्मिन् सकारे एकादेशोत्तरं प्रत्ययत्वधर्मस्य निहितत्वेपि अवशेषत्वात् प्रत्ययस्य अवशेषत्वात् तस्मिन् सकारे प्रत्ययत्वधर्मः अवशिष्टश्चेदपि ततः परं रात्सस्य इति सूत्रेण तस्य च सकारस्य लोपे उर् इत्येकादेशे प्रत्ययत्वसम्पादनं दुर्लभमेव। यस्य अकारस्य स्थाने उर् आदेशः प्रवृत्तः सः न प्रत्ययः। एवं सति उर् इत्यत्र रेफस्य स्थाने प्रवृत्तस्य विसर्गस्य प्रत्ययत्वाभावेन प्रत्ययावयव भिन्नत्वात् षत्वं प्राप्तमेव सिद्धान्तपक्षेपि। एतदेव अभिप्रेत्य प्रकृतसूत्रे उरन्रपरः इति सूत्रे भाष्ये च उक्तम् इह कस्मात् न भवति पितुः करोति अप्रत्ययस्य इति षत्वं प्राप्नोति। अप्रत्यय विसर्जनीयस्य इत्युच्यते प्रत्यय विसर्जनीयश्चायं। लुप्यते अत्र प्रत्यय विसर्जनीयः रात्सस्य इति। एवं च सिद्धान्तपक्षे च मातुः कार्यं मातुः कृतम् इत्यादौ प्रत्ययावयव भिन्नत्वेन षत्वं स्यादेव। तद्वारं च भ्रातुष्पुत्रा इति शब्दस्य कस्कादिगणे पाठेन एकादेशास्त्रनिमित्तकस्य विसर्गस्य षत्वं न इत्यभिप्रायेण वार्यते इति बोध्यम्। ततः परं द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति सूत्रस्य व्याख्या क्रियते। अत्र द्विः त्रिः चतुः द्विस्त्रिश्चतुरिति कृत्वोऽर्थे इति सूत्रम्। विसर्जनीयस्य सः इत्यस्मात् सूत्रात् विसर्जनीयस्य इति षष्ट्यन्तं पदम् अनुवर्तते। इणशः इत्यस्मात् सूत्रात् शः इति प्रथमान्तं पदम् अनुवर्तते। कुप्पौ कप्पौ च इत्यस्मात् सूत्रात् कुप्पोः इति सप्तम्यन्तं पदम् अनुवर्तते। द्विः क्रियायाभ्यावृत्तिगणने कृत्वसुच् इति सूत्रेण संख्यावाचकात् क्रियाया आवृत्तिगणने कृत्वसुच् प्रत्ययः विधीयते। द्वित्रिचतुर्भ्यः सुच् इति सूत्रेण द्वित्रिचतुर्भ्यः शब्देभ्यः तस्मिन्नेवार्थे सुच् प्रत्ययो विधीयते। एवं च द्वित्रिचतुर्भ्यः शब्देभ्यः सुच् प्रत्यये कृते द्विः त्रिः चतुः इति रूपम्। एवं च सुच् प्रत्ययस्य कृत्वसुजर्थे प्रवृत्तः इति सुचः सकारस्य स्थाने आदिष्टः विसर्गः कृत्वोऽर्थः सञ्जातः। कृत्वोऽर्थे इति पदं विसर्जनीयस्य इत्यस्य विशेषणं च। कृत्वोऽर्थे यो विसर्गः कृत्वसुच् प्रत्ययस्य अर्थे यो विसर्गः प्रवृत्तः तस्य विसर्गस्य षत्वं भवति। द्विशब्दात् परत्र विद्यमानस्य त्रिशब्दात् परत्र विद्यमानस्य चतुर्शब्दात् परत्र विद्यमानस्य विसर्गस्य यस्तावत् कृत्वोऽर्थे प्रवृत्तः तस्य विसर्गस्य षत्वं भवति कुप्पो प्रयो इत्यर्थः सिद्धः। एवं च कृत्वोऽर्थ विसर्गस्य द्वित्रिचतुर्भ्यः परस्य बा षत्वं स्यात् इत्यर्थः सिद्धः। तर्हि द्विः करोति तत्र प्रत्ययावयवत्वाद् इदुपदस्य च प्रत्यय सूत्रेण षत्वे अप्राप्ते। कुप्पौ कप्पौ च इति सूत्रेण जिह्वामूलीये प्राप्ते। जिह्वामूलीय बाधनार्थं विकल्पेन षत्वसिद्ध्यर्थं सूत्रमिदम् आरब्धं। द्विः करोति अनेन सूत्रेण विकल्पेन षत्वे द्विष् करोति षत्वभावक्षे द्विः करोति त्रिष् करोति त्रिः करोति चतुष् करोति चतुः करोति इत्यादीनि उदाहरणानि सिद्ध्यन्ति। अत्र सूत्रे कृत्वोऽर्थे इति पदं किमर्थम् इति प्रश्नः। अत्र प्रश्नस्य अयम् आशयः तत्र कृत्वोऽर्थे इति विसर्गः इत्यत्र अन्वेति कृत्वसुजर्थे यो विसर्गः तस्य विसर्गस्य षत्वम् इत्यर्थः लब्धः तेन। चतुः इत्यत्र यो विसर्गः सः सर्वदा सुच् प्रत्ययस्य स्थाने सकारस्य स्थाने प्रवृत्तः विसर्ग एव इति भवितुं नार्हति। चतुर्शब्दः रेपान्तः तत्र रेपस्य स्थाने प्रवृत्तः। चतुर्शब्दात् सुच् प्रत्यये कृते
उकार चकारयोः अनुबन्धत्वेन लोपे चतुर्स् इति जाते रात्सस्य इति सूत्रेण सकारस्य लोपे रेपस्य विसर्गे चतुः इति रूपम्। इदानीम् अयं चतुः इति शब्दः सुजन्तः अथवा केवलं चतुः इति चतुष्कपालः इत्यादौ यः चतुः कपालः इत्यत्र वर्तमानः यः विसर्गः सः कृत्वोऽर्थे नास्ति। चतुर्षु कपालेषु संस्कृतः पुरोडाशः चतुष्कपालः इति। तत्र चतुर्सु कपालसु इत्यवस्थायां तत्र संस्कृतम् इति सूत्रेण तद्धितप्रत्ययो भवति। तद्धितप्रत्यये कृते तद्धितार्थोदरपदसमाहारे च सूत्रेण समासः। समासत्वात् प्रातिपदिकसंज्ञा सुब्लुक् द्विगोर्लुगणपत्ये इति सूत्रेण अनपत्यार्थक तद्धितप्रत्ययस्य लुक् भवति दिगुसमासात्। लुकि कृते चतुर्सु कपालसु इति जाते समासत्वात् प्रातिपदिकसंज्ञा सुब्लुक् चतुर्कपाल इति जाते रेपस्य विसर्गो भवति कर्फरकत्वात् चतुः कपाल इति रूपम्। अत्र यो विसर्गः वर्तते सः न सुजर्थकः। तर्हि तत्र षत्ववारणार्थं कृत्वोऽर्थे इति पदं तत्र उक्तम्। स च विसर्गः कृत्वोऽर्थे नास्ति, अतः तत्र विकल्पेन षत्वं नास्ति, अपितु इदिदुपदस्य च प्रत्ययसूत्रेण नित्यतया एव षत्वं भवति। चतुष्कपालः इति रूपं सिद्ध्यति। एवं च चतुः कपालः इत्यत्र षत्ववारणार्थं कृत्वोऽर्थे इति विसर्गस्य विशेषणम् इति वक्तव्यम्। परन्तु अत्र प्रश्नः जायते, द्विः त्रिः इति रूपं तु द्विशब्दात् सुच् प्रत्यये कृते एव रूपं, त्रिशब्दात् सुच् प्रत्यये कृते एव रूपं द्विः त्रिः इति। एवं च आभ्यां सहचरितत्वात् चतुः इति शब्दोऽपि सुजन्त एव गृह्यते। तर्हि कृत्वोऽर्थे इति पदं व्यर्थम्। तत्र काचित् परिभाषा वर्तते, सहचरिता सहचरितयो सहचरितस्यैव ग्रहणम् इति। द्विः त्रिः सुजन्त द्वित्रिशब्दाभ्यां सहचरितत्वात् अत्र चतुष्शब्दोऽपि सुजन्त एव गृह्यते। तेन चतुष्कपालः इत्यत्र विकल्पेन षत्वं न, अपितु नित्यमेव षत्वम्। एवं सति अनया परिभाषया एव सुजन्तस्य चतुष्शब्दस्य ग्रहणे कृत्वोऽर्थग्रहणं सहचरिता सहचरितयो सहचरितस्यैव ग्रहणम् इति परिभाषाया अनित्यत्वं ज्ञापयति। तेन दीधी वेबीठाम् इत्यत्र इट् शब्देन दीधी वेबी धातुभ्यां सहचरितत्वेपि इट् धातुः न गृह्यते, अपितु इडागमः गृह्यते। परिभाषायां सहचरित शब्देन सदृशस्यैव ग्रहणं पंचम्यपांग परिभिहिति सूत्रेण परियोगे कर्म प्रवचनयोगे पंचमी विहिता। लक्षणादिद्योतक परियोगे तु द्वितीया भवति, परन्तु तत्रापि पंचमी स्यादित्याशंका कृता। तत्रापि पंचमी प्राप्नोति इत्याशंक्य परिहि वर्जनार्थे अवर्जनार्थे च वर्तते। अप इत्येतत्तु वर्जनार्थे एव वर्तते। एवं सति वर्जनार्थकस्य अप शब्दस्य योगे पंचमी विधानेन तत्सहचरितः अयं परिशब्दोऽपि वर्जनार्थक परिरेव गृह्यते। अतः वर्जनार्थक परियोगे एव पंचमी विभक्तिर्भवति, न तु लक्षणादिद्योतक परिशब्दयोगे इति तत्र पंचमी वारिता। एवं च सदृशानामेव सहायत्वं, सदृशानामेव सहचरणं च भवति। यथा गोः सहायकभूतः अन्यः गौरेव न तु अश्वः न गर्दभः, यथा लोके दृष्टान्तः वर्तते तद्वदेव सदृशानामेव सहायत्वं तेषामेव सहचरणं च भवति। एवं च अत्र सहचरित शब्देन सदृशानामेव ग्रहणं बोध्यम्। एवं च कृत्वोर्थग्रहणं सहचरिता सहचरितयो सहचरितस्य इति ग्रहणमिति परिभाषायाः अनित्यत्वं ज्ञापयति। अतः चतुशब्देन सुजन्तस्यैव ग्रहणम् इत्येतदर्थबोधनाय पुनः कृत्वोऽर्थे इति विशेषणं विसर्गस्य देयं जातम्। अनन्तरं शर्परे विसर्जनीयः इति सूत्रस्य व्याख्यां पश्यामः। शर्परे विसर्जनीयः इति सूत्रम्। विसर्जनीयस्य सह इत्यस्मात् सूत्रात् विसर्जनीयस्य इति पदम् अनुवर्तते। शर्परे विसर्जनीयः इति पदविभागः अत्र बोध्यः। खरवसानेर् खरी च इत्यस्मात् सूत्रात् खरी इति पदम् अनुवर्तते। शर्परः यस्मात् सः शर्परः तस्मिन् शर्परे करी इत्येतत् तस्य विशेषणम्। एवं च शर्परे खरी विसर्गस्य विसर्गस्यादिति तदर्थः लब्धः। विसर्गस्य विसर्गविधानं खरिपरे विसर्जनीयस्य सः इति सूत्रेण सत्वबाधनाय। शर्परे न विसर्गस्य विसर्गविधानं पुनः विसर्गविधानं किमर्थं? सत्वबाधनार्थं। सत्वबाधनमेव इष्टं चेत् शर्परे न इति सत्वनिषेधस्तु नोक्तः।
तथा उक्ते सति वासः क्षौमम् इत्यादौ सत्वे वारितेपि शर्परे खरि सत्वस्य वारितेपि जिह्वामूलीयवारणं न स्यात्। तत्र तु शर्परे करि विसर्गस्य न कश्चन विकारः इष्टः। अतः विसर्गस्य पुनः विसर्गविधानेन विकारमात्रं सर्वोऽपि विकारः विसर्गस्य बाध्यते इति बोध्यम्। विसर्जनीयस्य सः अशर्परे इत्यपि न सूत्रितम्। कुप्पौ कप्पौ च इत्यत्र अशर्परे इत्यस्य अनुवृत्त्या शर्परे करि जिह्वामूलीयवारण संभवेपि तत्रैव चकारेण विसर्गानुकर्षणस्य लाभात्। एवं सति कः करोति इत्यादौ जिह्वामूली एव सर्वदा स्यात् न तु विसर्गः। अतः पूर्वोक्तवत् विसर्जनीयस्य सः अशर्परे इति तु न सूत्रितम्। अतः यथा न्यासमेव युक्तम्।